मित्राणि नमस्काराः। कर्तृवाच्यं कर्मवाच्यं भाववाच्यम् इति विषयम् अधिकृत्य अस्मिन् पाठे उपस्थितानां भवतां सर्वेषां हार्दिकं स्वागतम्। अस्य विषयस्य प्रथमपाठे अस्माभिः कर्तृवाच्यम् आदाय विशेषरूपेण चर्चा विहिता। तस्य द्वितीयपाठे कर्मवाच्यं भाववाच्यं च आदाय अस्माभिः मुख्यतया चर्चा करिष्यते। अद्यतनस्य व्याख्यानस्य रूपरेखाः सन्ति। इत्थं कर्मवाच्यं संरचना, भाववाच्यं संरचना, कर्मवाच्य परिज्ञानं, भाववाच्य परिज्ञानं, वाच्य परिवर्तन नियमाः। एतेषु विषयेषु एकैकं विषयम् आदाय अस्माभिः क्रमेण चर्चा विधास्यते। तत्र सर्वप्रथमं कर्मवाच्यस्य संरचनाविषये अस्माभिः चर्चा क्रियते। सर्वप्रथमम् इदं ज्ञातव्यं यत् कर्मवाच्यं कदा भवति। यदा धातोः तिङ् प्रत्ययः कृत् प्रत्ययो वा कर्मणि अर्थे प्रयुज्यते तदा वाक्यसंरचना कर्मवाच्ये भवति। यतोहि अस्माभिः ज्ञायते यत् धातोः तिङ् प्रत्ययः कर्तरि अर्थे, कर्मणि अर्थे, भावे अर्थे च भवति। तथैव कृत् प्रत्ययोऽपि कर्तरि, कर्मणि, भावे च भवति। प्रथमे पाठे अस्माभिः उक्तं यत् यदा धातोः कर्तरि अर्थे तिङ् प्रत्ययः कृत् प्रत्ययो वा भवति तदा कर्तृवाच्यं जायते। तथैव यदा धातोः तिङ् प्रत्ययः कृत् प्रत्ययो वा कर्मणि अर्थे भवति तदा कर्मवाच्यं जायते। अतः अस्माभिः तिङन्त क्रियापदस्य प्रयोगेण ज्ञायते यत् इदं वाक्यं कर्मवाच्ये अस्ति। यतोहि कर्मणि भावे च लकारे आगते सति रूपाणि पृथग्विधानि अर्थात् अन्यादृशानि एव भवन्ति। तानि रूपाणि दृष्ट्वा अस्माभिर्ज्ञायते यद् अत्र कर्मवाच्यप्रयोगः अस्ति। यथा भू इत्यादीनां धातूनां कर्मणि अर्थे लकारे सति रूपम् एतादृशं भवति। भूधातोः लट् लकारे भूयते इत्यादि, पठ धातोः लट् लकारे पठ्यते इत्यादि, लिख धातोः लिख्यते इत्यादि, गम धातोः गम्यते इत्यादि एवं क्री धातोः क्रियते इत्यादि। एतेषां धातुरूपाणां प्रयोगेन ज्ञातुं शक्यं यत् इदं वाक्यं कर्मवाच्यम् अस्ति। यथा बालकेन पाठः पठ्यते इति वाक्ये पठ्यते इति प्रयोगेण ज्ञायते यद् अत्र पठधातोः कर्मणि प्रत्ययः वर्तते, तेन इदं वाक्यं कर्मवाच्यम् अस्ति। कर्मवाच्यस्य द्वितीयं परिज्ञानं ज्ञातव्यं यत् अस्मिन् वाच्ये कर्तरि तृतीया विभक्तिः भवति, कर्मणि च प्रथमा विभक्तिः भवति। इदं कर्मवाच्यस्य अपरं परिज्ञानं वर्तते। यतोहि धातोः तिङ् प्रत्ययः कृत् प्रत्ययो वा कर्मणि अर्थे भवति, अतः तेन तिङा कृता वा प्रत्ययेन तत्र कर्म उक्तं भवति, कर्ता च तत्र अनुक्तो भवति। अतः उक्ते कर्मणि प्रथमा विभक्तिर्भवति। यथा अस्माभिः पूर्वस्मिन् अपि पाठे ज्ञातं यत् उक्तासु सर्वासु विभक्तिषु प्रथमैव भवति। यतोहि विभक्तिप्रकरणे अनभिहिते इति अधिकारसूत्रं वर्तते, यस्य अर्थो भवति अनुक्ते, अर्थात् यः कर्ता अनुक्तः भवति
तस्मिन् कर्तरि तृतीया भवति, कर्तृकरणयोस्तृतीया इति सूत्रेण। एवम् एव अनुक्ते कर्मणि द्वितीया भवति, कर्मणि द्वितीया इति सूत्रेण। अनुक्ते करणे तृतीया भवति, कर्तृकरणयोस्तृतीया इति सूत्रेण। अनुक्ते संप्रदाने चतुर्थी भवति, चतुर्थी संप्रदाने इति सूत्रेण। एवं अपादाने पंचमी इति अनुक्ते अपादाने पंचमी, सप्तम्यधिकरणे च इति सूत्रेण अनुक्ते अधिकरणे सप्तमी भवति। यतो हि कर्मवाच्ये कर्ता अनुक्तः अस्ति, अतः अस्मिन् वाच्ये अनुक्ते कर्तरि तृतीया विभक्तिर्भवति। तेन कर्तरि तृतीयां कर्मणि प्रथमां च दृष्ट्वा वयं जानीमो यत् इदं वाक्यं कर्मवाच्ये अस्ति। यथा रामेण ग्रामो गम्यते, अस्मिन् वाक्ये रामेण इति कर्तरि तृतीया अस्ति, ग्रामः इति कर्मणि प्रथमा अस्ति, गम्यते इति च कर्मणि लकारः वर्तते। तेन इदं कर्मवाच्यम् इति स्पष्टं ज्ञातुं शक्यते। तृतीयं परिज्ञानं कर्मणि इव क्रियायां पुरुषवचने। यथा कर्तृवाच्ये कर्तुः अनुसारं तिङन्त क्रियापदे पुरुषवचने भवतः, तथैव कर्मवाच्ये तिङन्त क्रियापदे पुरुषवचने कर्मणः अनुसारं प्रयुज्यते। अर्थात् कर्मणि यः पुरुषः यद् वचनं च प्रयुज्यते, स एव पुरुषः तदेव वचनं च तिङन्तक्रियायाम् अपि प्रयुज्यते। यथा छात्रेण ग्रन्थः पठ्यते, छात्रेण ग्रन्थौ पठ्येते, छात्रेण ग्रन्थाः पठ्यन्ते, मया त्वं पाठ्यसे, मया युवां पाठ्येथे, मया यूयं पाठ्यध्वे, गुरुणा अहं पाठ्ये, गुरुणा आवां पाठ्यावहे, गुरुणा वयं पाठ्यामहे। एषु उदाहरणेषु अस्माभिः दृश्यते यत् ग्रन्थः इति कर्मणि यः पुरुषः अर्थात् प्रथमपुरुषः एकवचनं च वर्तते, तथैव पठ्यते इति क्रियापदेपि प्रथमपुरुषैकवचनं। ग्रन्थौ इति कर्तरि यथा प्रथमपुरुष द्विवचनं, तथैव पठ्येते इति क्रियायाम् अपि प्रथमपुरुष द्विवचनं वर्तते। ग्रन्थाः इति कर्मणि यदि प्रथमपुरुष बहुवचनं वर्तते, तथैव पठ्यन्ते इति क्रियापदेपि प्रथमपुरुष बहुवचनं वर्तते। एवमेव कर्म त्वम् इति मध्यमपुरुषैकवचनम् अस्ति, तर्हि पाठ्यसे इति क्रियायाम् अपि मध्यमपुरुषैकवचनं। कर्मणि युवाम् इत्यत्र यदि मध्यमपुरुष द्विवचनं वर्तते, तर्हि पाठ्येथे इति क्रियायाम् अपि मध्यमपुरुष द्विवचनं। कर्मणि यूयम् इत्यत्र यदि मध्यमपुरुष बहुवचनम् अस्ति, तर्हि पाठ्यध्वे इत्यत्र क्रियायाम् अपि मध्यमपुरुष बहुवचनम्। एवमेव कर्मरूपेण यदि अहम्, आवां, वयम् इति उत्तमपुरुष प्रयोगाः सन्ति, तर्हि क्रियायाम् अपि उत्तमपुरुषस्यैव प्रयोगः दृश्यते। यथा पाठ्ये, पाठ्यावहे, पाठ्यामहे इत्यादि। अत्र ग्रन्थः इति कर्मणि यदि प्रथमपुरुषैकवचनं वर्तते चेत् क्रियायाम् अपि पठ्यते इत्यत्र प्रथमपुरुषैकवचनम् एव अस्ति। यदि वयम् इति कर्मणि उत्तमपुरुष बहुवचनं वर्तते, तदा पाठ्यामहे इति क्रियापदेपि उत्तमपुरुष बहुवचनम् एव प्रयोक्तुं शक्यते, नान्यः पुरुषः नान्यद् वचनं वा। कर्मवाच्यस्य अन्यत् परिज्ञानम् अस्ति कर्मवद् लिङ्गवचन विभक्तयः। अर्थात् यदि वाक्ये कृदन्तक्रियापदं वर्तते, तदा कर्मणि इव क्रियापदे अपि लिङ्गं वचनं विभक्तिश्च भवति। यथा गुरुणा सह पाठितः, गुरुणा तौ पाठितौ, गुरुणा ते पाठिताः। एषु उदाहरणेषु कर्मणि सह इत्यत्र, तौ इत्यत्र, ते इत्यत्र च क्रमशः पुल्लिङ्गम्, एकवचनं, द्विवचनं, बहुवचनं च वर्तते।
तथैव पाठितः, पाठितौ, पाठिताः एषु क्रियापदेषु अपि पुल्लिङ्गं क्रमशः एकवचनं, द्विवचनं, बहुवचनं च वर्तते। एवमेव गुरुणा सा पाठिता, गुरुणा ते पाठिते, गुरुणा ताः पाठिताः। एषु उदाहरणेषु कर्मणि यथा स्त्रीलिङ्गं वर्तते सा, ते, ताः इत्यत्र, तथैव पाठिता, पाठिते, पाठिताः इति क्रियापदेपि स्त्रीलिङ्गम् एव वर्तते। किञ्च कर्मवत् एव वचनम् अपि वर्तते। सा इत्यत्र एकवचनं चेत् पाठिता इत्यत्र एकवचनं, ते इत्यत्र द्विवचनं चेत् पाठिते इत्यत्र द्विवचनं, ताः इत्यत्र बहुवचनं चेत् पाठिताः इत्यत्रापि बहुवचनम्। एवमेव गुरुणा शिष्यकुलं पाठितं, गुरुणा शिष्यकुले पाठिते, गुरुणा शिष्यकुलानि पाठितानि। एषु उदाहरणेषु कर्मणि नपुंसकलिङ्गं वर्तते, अत एव क्रियायाम् अपि नपुंसकलिङ्गं वर्तते। किञ्च कर्मवदेव क्रियायाम् अपि एकवचनं, द्विवचनं, बहुवचनं च अस्ति। अतः एषु उदाहरणेषु सः इति कर्मणि पुल्लिङ्गं प्रथमैकवचनं वर्तते चेत् तर्हि पाठितः इति क्रियापदेपि पुल्लिङ्गे प्रथमैकवचनं भवति। शिष्यकुलानि इति कर्मणि नपुंसकलिङ्गे बहुवचनं वर्तते चेत् पाठितानि इति क्रियापदेपि तथैव नपुंसकलिङ्गं बहुवचनं च भवति। एवञ्च निष्कर्षरूपेण अस्माभिः वक्तुं शक्यते यत् कर्मवाच्ये कर्तरि तृतीया विभक्तिर्भवति, यतोहि तत्र कर्ता अनुक्तः भवति। धातोः तिङ् प्रत्ययः कृत् प्रत्ययो वा कर्मणि अर्थे विहितो भवति, तेन कर्म उक्तं भवति, कर्ता च अनुक्तः भवति। अत एव तत्र अनुक्ते कर्तरि तृतीया विभक्तिर्भवति। किञ्च कर्मवाच्ये कर्मणि प्रथमा विभक्तिर्भवति, यतोहि कर्म तिङ् प्रत्ययेन वा कृत् प्रत्ययेन वा उक्तः भवति। अतः उक्ते कर्मणि प्रथमा विभक्तिर्भवति, यतोहि सर्वासु अपि विभक्तिषु यतोहि सर्वेषु अपि उक्तेषु कारकेषु प्रथमे विभक्तिर्भवति इति अस्माभिः ज्ञातम्। तिङन्त क्रियापदे कर्मणि इव पुरुषः वचनं च प्रयुज्यते, अर्थात् कर्मणि यः पुरुषः यद् वचनं च प्रयुक्तं भवति स एव पुरुषः, तदेव वचनं च तिङन्त क्रियापदे अपि अस्माभिः प्रयोक्तव्यम्। कृदन्त क्रियापदे कर्मणि इव लिङ्गवचनविभक्तयः प्रयुज्यन्ते, अर्थात् कर्मणि यल्लिङ्गं यद्वचनं या च विभक्तिर्भवति तदेव लिङ्गं तदेव वचनं सैव च विभक्तिः कृदन्त क्रियापदे अपि अस्माभिः प्रयोक्तव्या। अत्र कानिचित् उदाहरणानि प्रयुज्यन्ते, यानि उदाहरणानि दृष्ट्वा अस्माभिः एतत् सर्वं स्पष्टतया ज्ञातुं शक्यते। यथा उदाहरणं रामेण विद्यालयो गम्यते, इदं कर्मवाच्यम् अस्ति। अस्मिन् वाक्ये रामेण इति कर्तरि तृतीया अस्ति, विद्यालयः इति कर्मणि प्रथमा अस्ति, गम्यते इति कर्मणि लकारः अस्ति, यतोहि अत्र कर्म विद्यते विद्यालयः, तत्र प्रथमपुरुषैकवचनम् अस्ति, अतः क्रियायाम् अपि प्रथमपुरुषैकवचनम् एव प्रयुज्यते। द्वितीयम् उदाहरणं कृदन्तक्रियापदघटितस्य वाक्यस्य इदं वर्तते, बालकेन विद्यालयः गतः। इदमपि वाक्यं कर्मवाच्ये अस्ति। अस्मिन्नपि वाक्ये कर्तरि बालकशब्दे तृतीया वर्तते, कर्मणि विद्यालयशब्दे प्रथमा वर्तते। गतः इति कृदन्तक्रियापदे लिङ्गं वचनं विभक्तिश्च कर्मवद् भवति। विद्यालयः इति कर्मणि यथा पुल्लिङ्गं प्रथमैकवचनं वर्तते, तथैव गतः इति क्रियायाम् अपि पुल्लिङ्गं प्रथमैकवचनं च विद्यते। एवं कर्मवाच्यस्य कानिचित् परिज्ञानानि
अस्माभिः ज्ञातानि। अग्रे भाववाच्यम् अधिकृत्य तस्य संरचना तस्य च परिज्ञानानि अस्माभिः विचार्यन्ते। भाववाच्यं तदैव भवति यदा वाक्ये कर्म न प्रयुज्यते। कर्मणः प्रयोगे तु कर्मवाच्यं भवति, न भाववाच्यम्। इदानीं ज्ञातव्यं कदा भवति भाववाच्यम् इति। भाववाच्यं तदा भवति यदा धातोः तिङ् प्रत्ययः कृत् प्रत्ययो वा भावे अर्थे विधीयते। भावे लकारे सति रूपं तथैव भवति यथा कर्मणि लकारे, किन्तु भावे लकारे सति केवलं प्रथमपुरुषे एकवचने च रूपं भवति। मध्यमपुरुषे उत्तमपुरुषे च प्रयोगो न भवति, न च द्विवचने बहुवचने वा प्रयोगो भवति। अर्थात् भाववाच्ये तिङन्तम् एकमेव रूपं भवति प्रथमपुरुषैकवचनस्य। कर्ता यस्मिन् कस्मिन्नपि पुरुषे वचने वा भवतु क्रियायां सर्वदा प्रथमपुरुषैकवचनस्यैव प्रयोगो भवति। यथा उदाहरणैः स्पष्टीभविष्यति। छात्रेण पठ्यते, छात्राभ्यां पठ्यते, छात्रैः पठ्यते। एषु वाक्येषु कर्ता प्रथमपुरुषे वर्तते, छात्रेण इति एकवचनं, छात्राभ्याम् इत्यत्र द्विवचनं, छात्रैः इत्यत्र बहुवचनं, किन्तु सर्वत्र पठ्यते इति क्रियापदम् एकमेव भवति। एवमेव त्वया पठ्यसे युवाभ्यां, त्वया पठ्यते युवाभ्यां पठ्यते युष्माभिः पठ्यते। एषु वाक्येषु कर्तरि मध्यमपुरुषः अस्ति। त्वया इत्यत्र एकवचनं, युवाभ्याम् इत्यत्र द्विवचनं, युष्माभिः इत्यत्र बहुवचनं वर्तते, किन्तु क्रियायां प्रथमपुरुषैकवचनमेव भवति, पठ्यते इति। एवमेव मया पठ्यते, आवाभ्यां पठ्यते, अस्माभिः पठ्यते। एषु वाक्येषु कर्तरि उत्तमपुरुषे सत्यपि मया इत्यत्र एकवचनं, आवाभ्याम् इत्यत्र द्विवचनं, अस्माभिः इत्यत्र बहुवचनं यद्यपि वर्तते, तथापि क्रियायां पठ्यते इति प्रथमपुरुषैकवचनम् एव। एवं च भाववाच्ये तिङन्तक्रियापदे सर्वदा प्रथमपुरुषैकवचनम् एव प्रयुज्यते। कर्तरि कोऽपि पुरुषः किमपि वचनं वा भवतु। भाववाच्यस्य अन्यत् परिज्ञानं। कृदन्तक्रियापदे तु सर्वथा नपुंसकलिङ्गं प्रथमैकवचनम् एव च प्रयुज्यते। कर्ता यस्मिन् कस्मिन्नपि लिङ्गे वचने वा भवेत्। यथा रामेण गतं, रामाभ्यां गतं, रामैः गतम्। एषु उदाहरणेषु कर्तरि पुल्लिङ्गे सत्यपि क्रमशः एकवचने, द्विवचने, बहुवचने च सत्यपि क्रियायां गतम् इत्यत्र नपुंसकलिङ्गम् एकवचनम् एव वर्तते। तथैव त्वया गतं, युवाभ्यां गतं, युष्माभिः गतम्। एषु उदाहरणेषु कर्तरि क्रमशः एकवचने, द्विवचने, बहुवचने च सत्यपि गतम् इति क्रियायां नपुंसकलिङ्गम् एकवचनम् एव। एवमेव मया गतं, आवाभ्यां गतं, अस्माभिः गतम्। एष्वपि उदाहरणेषु कर्तरि क्रमशः त्रिष्वपि वचनेषु सत्स्वपि गतम् इति क्रियायाम् एकवचनम् एव नपुंसकलिङ्गमेव च भवति। संक्षेपतः अस्माभिः वक्तुं शक्यते यद् भाववाच्यस्य इमानि चिह्नानि सन्ति। भाववाच्ये कर्तरि तृतीया विभक्तिर्भवति। भाववाच्ये कर्मणः प्रयोगो न भवति, किंवा कर्मणः प्रयोगाभावे एव भाववाच्यं जायते। तिङन्तक्रियापदे प्रथमपुरुषैकवचनम् एव भवति, अन्यपुरुषवचनप्रयोगस्तत्र न भवति। कृदन्तक्रियापदे नपुंसकलिङ्गं प्रथमैकवचनम् एव भवति, अन्यद् लिङ्गं वचनं वा तत्र न प्रयुज्यते। एवं संक्षेपेण कर्मवाच्यस्य भाववाच्यस्य च परिचयं ज्ञात्वा इदानीम् अस्माभिः वाच्यपरिवर्तननियम विषये
ज्ञातव्यम्। वाच्यपरिवर्तनं कथं भवति, तत्र च के नियमाः भवन्ति। कर्तृवाच्ये यदि कर्म विद्यते तर्हि कर्तृवाच्यस्य कर्मवाच्ये परिवर्तनं भवति। यदि कर्तृवाच्ये कर्म न प्रयुक्तम् अस्ति तदा तस्य भाववाच्ये परिवर्तनं भवितुम् अर्हति। एवं च कर्तृवाच्यस्य कर्मवाच्ये भाववाच्ये वा परिवर्तनं भवति। तथैव कर्मवाच्यस्य भाववाच्यस्य च कर्तृवाच्ये परिवर्तनं भवति। परिवर्तननियमाः। कर्तृवाच्यस्य कर्मवाच्ये परिवर्तननियमाः। कर्तृवाच्ये कर्तरि प्रथमा भवति। वाच्यपरिवर्तनकाले तत्र तृतीया कर्तव्या, अर्थात् कर्तरि प्रथमायाः स्थाने कर्मवाच्ये भाववाच्ये वा तृतीया विधेया। कर्तृवाच्ये कर्मणि द्वितीया भवति, तस्याः स्थाने कर्मवाच्ये तत्र प्रथमा विधेया। कर्तृवाच्ये तिङन्तक्रियापदे कर्तरि लकारे सति यद्रूपं भवति तत् प्रयुज्यते। तत्र च कर्तरि इव पुरुषः वचनं च भवति, किन्तु कर्मवाच्ये कर्मणि लकारे सति यद्रूपं भवति तस्य प्रयोगः कर्तव्यः। तत्र च कर्मणि इव पुरुषवचने प्रयोक्तव्ये। उदाहरणं यथा छात्रः विद्यालयं गच्छति इति वाक्यं कर्तृवाच्ये वर्तते। अस्य वाक्यस्य वाच्यपरिवर्तनं कर्मवाच्ये भविष्यति, यतोहि अत्र वाक्ये कर्म विद्यते। वाच्यपरिवर्तने छात्रः इति कर्तरि या प्रथमा तत्र तृतीया कर्तव्या छात्रेण इति। एवं कर्मणि विद्यालयम् इत्यत्र या द्वितीया तस्याः स्थाने प्रथमा विधेया विद्यालयः इति। गच्छति इति क्रियापदस्य स्थाने कर्मणि लकारे सति यद् रूपं भवति तत् प्रयोक्तव्यं गम्यते इति। यतोहि विद्यालयः इति कर्म प्रथमपुरुषे एकवचने वर्तते, अतः क्रियायाम् अपि प्रथमपुरुषैकवचनम् एव भवति। तथा च छात्रः विद्यालयं गच्छति इति वाक्यस्य कर्मवाच्ये परिवर्तनम् इत्थं भवति, छात्रेण विद्यालयः गम्यते। एवं गुरुः त्वां पाठयति इति वाक्यस्य कर्मवाच्ये परिवर्तनं भविष्यति, गुरुणा त्वं पाठ्यसे। तथा अध्यापकाः अस्मान् पाठयन्ति इति वाक्यस्य वाच्य परिवर्तनं भविष्यति, अध्यापकैः वयं पाठ्यामहे। कर्तृवाच्ये क्रियापदं यदि कृदन्तं वर्तते तदा कर्तृवाच्ये क्रियायां कर्तुरनुसारं यल्लिङ्गं वचनं विभक्तिश्च आसीत् तत्सर्वं कर्मानुसारं कर्तव्यं। कर्तृकर्मणोः विभक्तिपरिवर्तननियमस्तु स एव, अर्थात् कर्तृवाच्ये कर्तरि या प्रथमा तस्याः स्थाने तृतीया कर्तव्या कर्मवाच्ये, किंच कर्तृवाच्ये कर्मणि या द्वितीया तस्याः स्थाने प्रथमा कर्तव्या कर्मवाच्ये। उदाहरणं यथा छात्रः आश्रमात् विद्यालयं गतवान् इति कर्तृवाच्यं वर्तते, अस्य कर्मवाच्यं भविष्यति छात्रेण आश्रमात् विद्यालयः गतः। एवं कर्तृवाच्यम् अस्ति छात्रः आश्रमात् विद्यालयं गतवान्, अस्य कर्मवाच्यं भविष्यति छात्रेण आश्रमात् विद्यालयः गतः। अत्र कर्तृवाच्ये छात्रः इति कर्तरि या प्रथमा आसीत् तस्याः स्थाने कर्मवाच्ये तृतीया कृता छात्रेण इति, किंच कर्तृवाच्ये विद्यालयम् इति कर्मणि या द्वितीया आसीत् तस्याः स्थाने प्रथमा कृता विद्यालयः इति। कृदन्त क्रियापदे गतवान् इत्यत्र कर्तरि क्तवतु प्रत्ययः आसीत्, तस्य स्थाने कर्मणि क्तौ प्रत्ययो विधातव्यः। किंच कर्तृवाच्ये कर्तरि इव छात्रः इत्यत्र यथा क्रियायां गतवान् इत्यत्रापि प्रथमा विभक्तिः पुल्लिङ्गम् एकवचनं च आसीत्। कर्मवाच्ये तु कर्मणि इव विद्यालयः इत्यत्र यथा पुल्लिङ्गं प्रथमा एकवचनं च प्रयुज्यते। कर्तृवाच्यस्य अन्यत् उदाहरणं बालिकाः विद्यालयं गृहं गतवत्यः, अस्य कर्मवाच्यं भविष्यति बालिकाभिः विद्यालयात् गृहं गतम्। अत्र कर्तृवाच्ये बालिकाः इति कर्तरि प्रथमा आसीत्, तस्याः स्थाने कर्मवाच्ये तृतीया कृता बालिकाभिः इति। तथा कर्तृवाच्ये कर्मणि गृहम् इत्यत्र द्वितीया आसीत्, तस्याः स्थाने कर्मवाच्ये गृहम् इत्यत्र प्रथमा कृता। गृहशब्दो नपुंसकलिङ्गे वर्तते, अतः प्रथमायां द्वितीयायां च समानमेव रूपं भवति। कर्तृवाच्ये गतवत्यः इति क्रियापदे कर्तरि क्तवतु प्रत्ययः आसीत्, तस्य स्थाने कर्मवाच्ये
कर्मणि क्त प्रत्ययः कृतः। उदाहरणान्तरं कर्तृवाच्यं बालिकाः विद्यालयात् गृहं गतवत्यः, कर्मवाच्यं बालिकाभिः विद्यालयात् गृहं गतम्। किंच कर्तृवाच्ये कर्तरि बालिकाभिः इत्यत्र यथा स्त्रीलिंगं प्रथमा बहुवचनम् आसीत् तथैव गतवत्यः इत्यत्रापि स्त्रीलिंगं प्रथमा बहुवचनं विहितं। परन्तु कर्मवाच्ये कर्मणि गृहम् इत्यत्र यथा नपुंसकलिंगं प्रथमैकवचनम् अस्ति तथैव गतम् इति क्रियायाम् अपि नपुंसकलिंगं प्रथमैकवचनं च विधातव्यम्। विशेषः वाच्यपरिवर्तने कर्तरि कर्मणि च विभक्तिरेव परिवर्तनं भवति, तत्र वचनपरिवर्तनं कदापि न कर्तव्यम्। एवं च संक्षेपेण वाच्यपरिवर्तननियमाः इमाः सन्ति। इदानीं कर्तृवाच्यस्य भाववाच्ये परिवर्तननियमाः उच्यन्ते। कर्तृवाच्ये कर्तरि प्रथमा भवति, तस्याः स्थाने भाववाच्ये तृतीया विधेया। कर्तृवाच्ये तिङन्त क्रियापदे कर्तुरनुसारं पुरुषवचने प्रयुज्येते, अर्थात् कर्तरि यः पुरुषः यद् वचनं भवति स एव पुरुषः तदेव वचनं च तिङन्त क्रियापदे प्रयुज्यते। किन्तु भाववाच्ये तिङन्त क्रियापदे प्रथमपुरुषैकवचनमेव भवति, अन्यः पुरुषः अन्यद् वचनं च नैव प्रयुज्यते। कृदन्त क्रियापदे कर्तृवाच्ये कर्तरि इव लिंगं वचनं विभक्तिश्च भवति, अर्थात् कर्तरि यल्लिंगं यद्वचनं या च विभक्तिर्भवति तदेव लिंगं तदेव वचनं सैव च विभक्तिः क्रियापदे प्रयुज्यते। यथा बालकः पठितवान्, बालकौ पठितवन्तौ, बालकाः पठितवन्तः, बालिका पठितवती, बालिके पठितवत्यौ, बालिकाः पठितवत्यः इत्यादि। किन्तु भाववाच्ये कृदन्तक्रियापदे सर्वथा नपुंसकलिंगं प्रथमैकवचनम् एव च भवति। यथा मया गतं, त्वया गतं, सर्वैः गतं, ताभिः गतम् इत्यादि। कर्तृवाच्यतः भाववाच्ये वाच्यपरिवर्तनस्य कानिचित् उदाहरणानि अत्र वक्ष्यन्ते। कर्तृवाच्यं भाववाच्यं। कर्तृवाच्यस्य उदाहरणं बालकाः क्रीडाक्षेत्रे क्रीडन्ति। अस्य भाववाच्यम् अस्ति बालकैः क्रीडाक्षेत्रे क्रीड्यते। कर्तृवाच्यं राधा शोभनं नृत्यति। अस्य भाववाच्यं राधया शोभनं नृत्यते। कर्तृवाच्यं मेघाः गतवन्तः। अस्य भाववाच्यं भवति मेघैः गतम्। कर्तृवाच्यं वयं श्रुतवन्तः। अस्य भाववाच्यं भवति अस्माभिः श्रुतम्। इदानीं कर्मवाच्यतो भाववाच्यतश्च कर्तृवाच्ये परिवर्तननियमाः उच्यन्ते। कर्तरि या तृतीया तस्याः स्थाने प्रथमा कर्तव्या। कर्मवाच्ये कर्मणि या प्रथमा तस्याः स्थाने द्वितीया विधातव्या। तिङन्तक्रियापदे कर्तरि लकारे सति यानि रूपाणि भवन्ति तानि प्रयोक्तव्यानि। कृदन्ते क्रियापदे कर्तरि अर्थे कृत् प्रत्ययः प्रयोक्तव्यः। कर्मवाच्ये तिङन्ते क्रियापदे पुरुषवचने कर्मानुसारं प्रयुक्ते आस्तां। कर्तृवाच्ये तु तत्र पुरुषवचने कर्तुरनुसारं प्रयोक्तव्ये। कर्मवाच्ये कृदन्तक्रियापदे लिंगवचनविभक्तयः कर्मानुसारं प्रयुक्ताः आसन्। कर्तृवाच्ये तु कर्तुरनुसारं ताः प्रयोक्तव्याः। भाववाच्ये तिङन्ते केवलं प्रथमपुरुषैकवचनम् आसीत्। कर्तृवाच्ये तु कर्तुरनुसारं तत्र पुरुषवचने प्रयोक्तव्ये। कृदन्तक्रियायां भाववाच्ये केवलं नपुंसकलिंगे प्रथमैकवचनं भवति। कर्तृवाच्ये तु कर्तरि इव तत्र लिंगं वचनं विभक्तिश्च प्रयोक्तव्या। अत्र कानिचित् उदाहरणानि सन्ति कर्मवाच्यतः कर्तृवाच्ये वाच्यपरिवर्तनस्य। कर्मवाच्यं कुम्भकारेण घटो नीयते। अस्य कर्तृवाच्यं भवति कुम्भकारः घटं नयति। कर्तृवाच्यं कर्मवाच्यं रामेण रावणो हतः। अस्य कर्तृवाच्यं रामः रावणं हतवान्। भाववाच्यतः कर्तृवाच्ये परिवर्तनस्य उदाहरणानि। भाववाच्यं क्रीडकैः कन्दुकेन क्रीड्यते। कर्तृवाच्यं क्रीडकाः कन्दुकेन क्रीडन्ति। भाववाच्यं बालिकाभिः भुक्तं। कर्तृवाच्यं
बालिकाः भुक्तवत्यः। मन्ये एभिः उदाहरणैः सर्वे वाच्यपरिवर्तननियमाः स्पष्टीभूताः स्युः। मित्राणि, अनयोः पाठयोः अस्माभिः कर्तृवाच्यस्य, कर्मवाच्यस्य, भाववाच्यस्य च संरचना ज्ञाता। एतेषां वाच्यानां परिज्ञानानि अस्माभिः ज्ञातानि। किञ्च कर्तृवाच्यतः कर्मवाच्ये भाववाच्ये च परिवर्तननियमाः, एवमेव कर्मवाच्यतः भाववाच्यतश्च कर्तृवाच्ये परिवर्तननियमाः अपि अस्माभिः सोदाहरणं ज्ञाताः। मन्ये एभिः उदाहरणैः सर्वे नियमाः स्पष्टीभूताः स्युः। भवतां सर्वेषां भूयो भूयः धन्यवादाः।